पञ्चविंशाख्यपूरुषः सप्तविंशतितारेशस् सप्तविंशतियोगकृत् द्वात्रिंशद्भैरवाधीशश् चतुर्त्रिंशन्महाह्रदः षट्त्रिंशत्तत्त्वसम्भूतेरष्टत्रिंशत्कलात्मकः पञ्चाशद्विष्णुशक्तिश्च पञ्चाशन्मातृकालयः द्विपञ्चाशद्वपुश्रेणी त्रिषष्ट्याक्षरसंश्रयः पञ्चाशदक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः चतुष्षष्टिमहासिद्धि योगिनी वृन्दवन्दितः नमदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलः चतुष्षष्ट्यर्थनिर्णेता चतुष्षष्टिकलानिधिः अष्टषष्टिमहातीर्थक्षेत्रभैरववन्दितः चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः शतानन्दः शतधृतिः शतपत्रायतेक्षणः शतानीखः शतमखः शतधारावरायुधः सहस्रपद्रनिलयः सहस्रफणिभूषणः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्रनाम संस्तुत्यः सहस्राक्षबलापहः दशसाहस्रफणिभृत् फणिराजकृतासनः अष्टाशीतिसहस्राद्य महर्षिस्तोत्रपाठितः लक्षाधारः प्रियाधारो लक्षाधारमनोमयः चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशकः चतुरशीतिलक्षाणां जीवानां देहसंस्थितः कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशुनिर्मलः शिवोद्भवाद्यष्टकोटिवैनायकधुरन्धरः सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणी प्रणतपादुकः अनन्तदेवतासेव्यो ह्यनन्तशुभदायकः अनन्तनामनन्तश्रीरनन्तोऽनन्तसौख्यदः अनन्तशक्तिसहितो ह्यनन्तमुनिसंस्तुतः अनन्तमुनिसंस्तुत ॐ नम इति श्रीगणेशसहस्रनामस्तोत्रं सम्पूर्णम्।